ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तद् एकवारं पठामः, स्मरामः। सर्वसमासान्तप्रकरणे वयं स्मः। तत्र षष्ठः पाठः गतपाठः प्रवृत्तः। तत्र अस्माभिः अचतुरविचतुर इत्यादि सूत्रे अवशिष्टानि उदाहरणानि पठितानि, विशिष्टाः तेषु उदाहरणेषु व्यवस्थाः ज्ञाताः। ततः परं ब्रह्महस्तिभ्यां वर्चसः इति सूत्रं पठितं। तत्रैव वार्तिकमेकं पल्यराजभ्यां चेति वक्तव्यम् इति। ततः अवसमन्धेभ्यस्तमसः इति सूत्रं पठितं। ततः श्वसोवसीयश्रेयसः इति सूत्रस्य आरम्भः केवलः कृतः आसीत्। तत्र तस्मिन् सूत्रे तस्य सूत्रस्य अस्माभिः पदच्छेदः किञ्च सूत्रार्थः दृष्टः। सूत्रार्थे विचारः क्रियमाणः अस्ति। पदच्छेदादिकं तु सर्वम् अस्माभिः तत्र सूक्ष्मतया दृष्टमेव। अस्तु, तर्हि व्याख्यायां कियान् भागः अस्माभिः गतपाठे पठितः, ततः अग्रे अद्य सरामः। आम्, तत्र आदौ तु वसीयस् इति शब्दस्य अर्थः बोधितः। ततः परं तस्यापि मूलतः व्युत्पत्तिः विचारिता। नाम वसुशब्दः अत्र प्रशस्तवाची भवति। तत्र प्रामाण्यमपि दत्तं, प्रामाण्यं यं कामयते वसीयान् स्यात् इत्यादौ तथा दर्शनादिति भावः। ततः ईयसुनि वसीयः इति मूले यदुक्तम्। अतिशयेन वसुरिति विग्रहे द्विवचनविभज्योपपदे तर्वीयसुनौ इति ईयसुनि, तुरिष्ठे मे यस्सु इत्यनुवृत्तौ टेरिति टिलोपे वसीयशब्दः इत्यर्थः इति अस्माभिः ज्ञातं पठितं। ततः श्वस् इति उपरि मूले उक्तं श्वस् शब्दः उत्तरपदार्थप्रशंसाम् आशीर्विषयमाह इति पङ्क्तेः समन्वयनम् अस्माभिः क्रियमाणम् आसीत्। अस्तु, ततः एव अग्रे वयं गच्छामः। किं कथयति व्याख्याता अस्याः पङ्क्तेः व्याख्याने? यद्यपि श्वसशब्दः कालविशेषवाची, आगामिदिवसः यः भवति तस्य दिवसस्य कथनाय श्वस इति शब्दः प्रयुज्यते, तथापि प्रकृते शब्दशक्तिस्वाभाव्यात् उत्तरपदार्थभूतां प्रशंसाम् आशीर्विषयं द्योतयति इत्यर्थः। समीचीनं। नाम शब्दशक्तिस्वाभाव्यात् तादृशः अर्थः द्योत्यते। केन? श्वस् इत्यनेन। अत्र श्वस्तनं दिनम् इत्यस्मिन् अर्थे श्वस् इति शब्दः न प्रयुज्यते। तत्र समासशक्तिवशात् श्वसशब्दः स्वशब्दस्य एवं तत्र अर्थः स्वीक्रियते अस्माभिः प्रयोगस्य अपेक्षाञ्च दृष्ट्वा। अतः एषा विशिष्टा काचित् शब्देषु विद्यमाना शक्तिः भवति, तद्बलादेव इदं सिद्ध्यति इत्यर्थः। अपि च उत्तरपदार्थभूतां प्रशंसाम् आशीर्विषयं द्योतयति खलु। आशिषः विषयः आशीर्विषयः इति। आशीर्विषयः कः? प्रशंसा। सा प्रशंसा कस्य? उत्तरपदार्थस्य प्रशंसा।
तद् उदाहरणे स्पष्टीभविष्यति अग्रे। अतः उत्तरपदार्थप्रशंसा रूपः यः आशीर्विषयः वर्तते तम् आशीर्विषयं नाम आशीर्वादात्मकं विषयं बोधयति एषः श्वस् इति शब्दः इति। आशीर्विषयम् इत्यस्मिन् सन्दर्भे अथवा इति एतत् पदविषये विशेषं कथयति व्याख्याता। आशिषः विषयः आशीर्विषयः इति षष्ठी तत्पुरुषसमासः, तम् इति षष्ठी समासः इति। समीचीनम्। प्रशंसाविशेषणम् आशीर्विषयम् इति नाम पङ्क्तौ श्वस् शब्दः उत्तरपदार्थप्रशंसाविषयमाः इति एतस्यां पङ्क्तौ प्रशंसा उत्तरपदार्थप्रशंसा इति एतस्य शब्दस्य विशेषणं भवति। किम्? आशीर्विषय इति। तत्र द्वितीयान्ततया पठितम् अस्ति। कुतः? तथा अपेक्षत्वात्। उत्तरपदार्थप्रशंसाम् आशीर्विषयम् इति। एवं खलु? तर्हि तत्र जिज्ञासा जायते। उत्तरपदार्थप्रशंसा इति विशेष्यपदं तु अस्ति स्त्रीलिङ्गे, आशीर्विषयः इति शब्दः अत्र स्वीकृतः पुल्लिङ्गे। पुल्लिङ्गस्य एव द्वितीया विभक्तेः एकवचनं खलु? किम्? आशीर्विषयम् इति। अतः तदर्थं कथयति अग्रे। विषयशब्दस्य नित्यपुल्लिङ्गत्वात् न स्त्रीलिङ्गता इति। विषयशब्दः यः वर्तते तस्य नित्यपुल्लिङ्गत्वात् तत्र स्त्रीलिङ्गता न भवति। विषया विषयम् इति वा न भवति। विषयशब्दः तत्र नित्यपुल्लिङ्गत्वे भवति। एवं खलु? आं, बहुव्रीह्यादिषु कदाचित् अन्यपदार्थलिङ्गं गृह्णाति, सः विषयः भिन्नः, परन्तु अत्र बहुव्रीहिः नास्ति। अत्र तु आशीर्विषयः, आशिषः विषयः आशीर्विषयः इत्येवं तत्र विगृह्यते। समीचीनम्। एवञ्च श्वसशब्दः अग्रे कथयति। एवञ्च श्वसशब्दः उत्तरपदार्थगतप्राशस्त्यद्योतकः इति फलितोऽर्थः। नाम उत्तरपदार्थगतं यद्वर्तते प्राशस्त्यं, अथवा उत्तरपदार्थस्य यत् प्राशस्त्यं वर्तते तद्योतकः नाम तस्य अर्थस्फोरकः वर्तते श्वसशब्दः अत्र इत्यर्थः। अग्रे कथयति। ननु तर्हि श्वसशब्दस्य उत्तरपदार्थगतप्राशस्त्यद्योतकत्वे अपि उत्तरपदसमानाधिकरण्याभावात् कथं विशेषणसमासः इत्यत आह। विशेषणसमासः क्व? श्वसो वसीयसम् इत्यत्र विशेषणसमासः कर्तव्यः वर्तते। श्वश्रेयसन् ते भूयात् इत्यत्र उभयत्रापि विशेषणसमासः वर्तते। तस्य अस्माभिः रूपसिद्धिवेलायां स्पष्टीकरिष्यते विषयः। तत्र श्वसो वसीयसन् ते भूयात् इत्यत्र श्वस् इति शब्दः यः वर्तते सः शब्दः वसीयसन् इत्यस्य शब्दस्य विशेषणसमासः भवति। अतः का आपत्तिः कृता? नाम तर्हि श्वसशब्दस्य उत्तरपदार्थगतप्राशस्त्यद्योतकत्वेपि उत्तरपदसामानाधिकरण्याभावात्, उत्तरपदेन सामानाधिकरण्यं तस्य नास्ति। एकार्थवृत्तित्वं सामानाधिकरण्यत्वम् इति अस्माभिः पूर्वं पठितं खलु? तत्र विशेषणविचारः कृतः। अतः सामानाधिकरण्यं नास्ति इति कृत्वा विशेषणसमासः कथं स्यात्? एवं खलु? वसीयसम् इत्यस्य विशेषणत्वेन श्वसशब्दः अत्र प्रयुज्यते। कुतः? तस्य प्रशंसामाह। श्वसो वसीयसन् ते भूयात्, श्वश्रेयसन् ते भूयात्, एवं रीत्या तत्र प्रयोगः क्रियते। भूयात् इति आशीर्वादार्थः अत्र गम्यमानः अस्ति इति कृत्वा तस्य आशीर्लिङ्गः प्रयोगः कृतः वर्तते।
अतः एवं रीत्या समासः न जायते, समासः क्लिष्टः अत्र इति कृत्वा कथयति, परिहारं कथयति। मयूरेति मूले पश्यन्तु, मयूरव्यंसकादित्वात् समासः इति। एवं किल, मयूरव्यंसकादित्वात् तत्र समासः कर्तव्यः। अस्माकं मयूरव्यंसकादिगणे तादृशाः बहवः शब्दाः तत्र पठिताः दृष्टाश्च, यत्र समासाय भवति कश्चन क्लेशः। न उक्तैः नियमैः समासविधानाय उक्तैः नियमैः समासं कर्तुं तत्र क्लेशः भवति। क्वचित् असामर्थ्यम् अस्ति, क्वचित् योग्यता नास्ति, क्वचित् विधानपरकाय सूत्राय तत्र अपेक्षितांशाः न लभ्यन्ते, यथा अत्र जायमानं वर्तते। सामानाधिकरणेन न लभ्यमानम् अस्ति, न लभ्यमानम् अस्ति इति कृत्वा एव तत्र मयूरव्यंसकादिगणे तत्र अस्य शब्दस्य पाठं कृत्वा तत्र तद्गणे पाठसामर्थ्यात् प्रकृते समासः वक्तव्यः इति काचित् युक्तिः दर्श्यते। कुतः? प्रयोगः साधनीयः खलु, प्रयोगः अपेक्षितः खलु इति कथयति अग्रे। तथा च आशीर्लिङ्गादिप्रयोगः एव अस्य प्रयोगे एव अस्य साधुत्वम् इति अभिप्रेत्य उदाहरति। नाम आशीर्लिङ्गादिप्रयोगः नाम आशीर्लिङ्लकारस्य क्रियापदस्य प्रयोगे सति एव अस्य तत्र प्रयोगस्य साधुत्वं भवति। श्वसो वसीयसम् इति। आशीर्भिन्नार्थे तु अस्य प्रयोगः न भवति खलु इति अभिप्रेत्य उदाहरति। किम् उदाहरति? श्वसो वसीयसम् इति, अतिशयेन प्रशस्तम् इति। अग्रिमा उदाहरणे मूले ते भूयात् इति यदुक्तं तद् अत्रापि योजनीयं। श्वसो वसीयसं ते भूयात् इति। नाम तव अतिशयेन प्रशस्तत्वं भवतु, अतिशयेन प्रशंसा तव भवतु इत्यर्थः। समीचीनं। ततः अग्रे उच्यते श्वः श्रेयसम् इति। नाम अन्यदुदाहरणं यद् वर्तते, एवं खलु। तत्र प्रशंसावाचकर्थः यः उक्तः अत्र, नाम प्रशंसात्वं यद् श्वस इति शब्देन द्योत्यते, तत्र श्वस्तनकालार्थः अपि भवति, परन्तु प्रशंसया सहितः भवति इत्यर्थः। श्वस्तनदिवसार्थोऽपि भवति, परन्तु प्रशंसा सहितः भवति इति। नाम श्वस्तनदिवसार्थः न ग्राह्यः इति तु नोक्तं कुत्रापि। पूर्वं पश्यन्तु भवन्तः किमुक्तं। यद्यपि श्वशब्दः कालविशेषवाची, तथापि प्रकृते शब्दशक्तिस्वाभाव्यात् उत्तरपदार्थभूतां प्रशंसाम् आशीर्विषयं द्योतयति इति तत्र श्वस्तनदिवसार्थः अपि अत्र ग्राह्यः, परन्तु तेन सह प्रशंसार्थः अपि अतिरिक्तः अत्र योजनीयः इति कश्चन एकः हिंदी टीकाकारः अस्य अर्थं कृतवान् उदाहरणस्य। कथं कृतवान्? कल का दिन तुम्हारे लिए प्रशस्त होवे, श्वश्रेयसं ते भूयात्, कल का दिन तुम्हारे लिए कल्याणकारी होवे। परन्तु एवं रीत्या उदाहरणस्य अर्थः यः कृतः तत्र सः अर्थः तु चिन्तनीयः इति मम भाति। कुतः? यतः साक्षात् उक्तं खलु, श्वशब्दः उत्तरपदार्थप्रशंसाम् आशीर्विषयम् आह इति। व्याख्यात्रापि उक्तं, यद्यपि श्वसशब्दः कालविशेषवाची, तथापि प्रकृते शब्दशक्तिस्वाभावात् उत्तरपदार्थभूतां प्रशंसाम् आशीर्विषयं द्योतयति इति। नाम प्रशंसां द्योतयति, तर्हि श्वस्तनदिवसार्थं न द्योतयति इति भाति। अत एव प्रथमावृत्तिकारः तत्र लिखति उदाहरणं, कल अति प्रशस्त हो, कल कल्याण हो,
तेनापि श्वस्तनदिवसस्य अर्थः गृहीतः वर्तते, श्वस्तनदिवसार्थोपि गृहीतः वर्तते, तेन सह प्रशंसार्थोपि स्वीकृतः वर्तते इति। तत्रापि प्रशंसार्थे सत्यपि आशीर्विषयः अपि तत्र योजनीयः वर्तते। आशीर्विषयार्थोपि तत्र गम्यमानः स्यात् इत्यपि न विस्मर्तव्यम्। अतः तत्र वस्तुतः निर्णयत्वेन मम तु इत्थमेव भाति, एतान् अन्यान् टीकाकारान् अपि दृष्ट्वा, अपि च श्वस्तनदिवसस्य निषेधस्तु न उक्तः प्रकृते अपि, आं शब्दशक्तिस्वाभाव्यात् उत्तरपदार्थप्रशंसाविषयं कथयति। तत्रापि कीदृशं प्रशंसाविषयम्? आशीर्विषयं प्रशंसां कथयति। कीदृशीं प्रशंसां कथयति? आशीर्विषयं प्रशंसां कथयति इति। तर्हि तत्र श्वस्तनदिवसार्थः न ग्राह्यः इति तु न स्यात्, परन्तु श्वस्तनदिवसार्थे गम्यमाने अपि तत्र प्रशंसायाः विषयः आशीर्वादे सति तत्र ग्राह्यः इति। अतः एव तत्र कल् कल्याणो इति प्रथमवृत्तिकारः कथयति, अथवा अपरः हिन्दीटीकाकारः कल का दिन तुम्हारे लिए प्रशस्त हो इति। नाम तत्र आशीर्वादः अपि अस्ति, श्वस्तनदिवसार्थोपि तत्र गृह्यते। अतः अत्र एवं रीत्या समन्वयनं कर्तव्यम्। केवलः शुद्धः श्वसशब्दः यः वर्तते सः शुद्धम् विषयं प्रशंसाम् एव कथयेत्, स्वकीयम् अर्थं पूर्णतया त्यजेत् इति तु न स्यात्। अतः एताम् अत्र स्पष्टतां भवन्तः अवश्यं कुर्युः इति अहं भावयामि। भवतु नाम। अग्रे किं कथयति पश्यामः। उदाहरणान्तरं कथयति, नाम द्वितीयम् उदाहरणं कथयति। किं व्याख्याता किं कथयति? श्वश्रेयसम् इति। तत्र अतिशयेन प्रशस्तम् इति विग्रहे प्रशस्तशब्दात् ईयसुन्, समीचीनं। प्रशस्त ईयस इति, ईयसुनः किम् अवशिष्यते? ईयस् इति। प्रशस्तशब्दात् ईयसन् इति वक्तव्यं वा प्रशस्य इति शब्दात् ईयसुन् वक्तव्यः? प्रशस्य इत्यस्मात् ईयसुन् वक्तव्यः इति मम भाति। कुतः? अतः एव तत्र प्रशस्यस्य श्रः इति यत् सूत्रं वर्तते, तेन सूत्रेण प्रशस्य शब्दस्य स्थाने श्र इति आदेशः क्रियते। प्रशस्त इति शब्दस्य स्थाने श्र इति आदेशो न भवति। प्रशस्य इति शब्दस्य अकारान्तस्य स्थाने श्र इति आदेशः भवति। अतः अतिशयेन प्रशस्यः इति विग्रहः कर्तव्यः इति मम भाति। एकक्षणम्। परत्र विग्रहादिकं न दृश्यते। भवतु। प्रशस्यस्य श्रः इत्यनेन तु इदमेव ज्ञायते किल, यत् प्रशस्य शब्दस्य स्थाने श्र इति आदेशः क्रियते, अतः तत्र प्रशस्यशब्दः ग्राह्यः विग्रहादिषु इति भाति। अस्तु, ईयसुन् विहितः का स्थितिः आयाता? प्रशस्य इति शब्दं यदि स्वीकुर्मः, प्रशस्य ईयस्, ततः परं प्रशस्यस्य श्रः इत्यनेन सूत्रेण प्रशस्य इति शब्दस्य स्थाने श्र इति आदेशः। श्र ईयस्। अग्रे कथयति प्रकृत्यैकाच् इति प्रकृतिभावान् टिलोपः, नाम प्रकृतिभावः अत्र भवति, अतः कृत्वा तत्र श इत्यस्य टिलोपः न भवति। अतः किं लभ्यते? श्र ईयस् आदुगुणः, अग्रे गुणः भवति श्रेयस् इति। श्रेयस् इति रूपम् इति कथयति अग्रे। समीचीनम्। अग्रे कथयति श्वसशब्दस्तु उत्तरपदार्थगतप्रशंसाद्योतकः इत्युक्तमेव। श्वश्रेयसन् शिवं भद्रम् इति इत्यमरः। श्वश्रेयसमिति मङ्गलस्य, कल्याणस्य, भद्रस्य नामान्तरं भवति इति।
ते भूयादिति तु नाम मूले यद् उक्तं ते भूयात् इति या क्रिया या योजिता वर्तते, ते भूयात् इति तु उभयत्रापि सम्बध्यते, नाम उभयत्रापि तस्य सम्बन्धः वर्तते इत्यर्थः। श्वसो वसीयसन्ते भूयात्, श्वश्रेयसन्ते भूयात् इति। श्रेयः नाम कल्याणं, मङ्गलं, भद्रम् इत्यर्थः। श्वश्रेयसम् इत्यस्यापि सः तादृशः अर्थः एव अत्र भवति। आशीर्वादः तत्र एकः अतिरिक्तः अन्तर्भवति इति तु स्पष्टता तत्र कर्तव्या। एवञ्च एतावान् विशेषः श्वसो वसीयश्रेयसः इति सूत्रगतः वर्तते। तदधुना वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति इत्थम् अन्ववतप्ताद्रहसः इति। तत्र पञ्चमी विभक्तेः एकवचनं भवति अन्ववतप्तात् इति। रहसः इत्यपि पञ्चमी विभक्तेः एकवचनम् एव भवति। अन्ववतप्तात् इत्यस्य पदस्य तत्र ज्ञातव्यः विग्रहः। अनुश्च अवश्च तप्तश्च अन्ववतप्तं तस्मात् अन्ववतप्तात् समाहारद्वन्द्वः अत्र वर्तते। अच् प्रत्यन्ववपूर्वात् सामलोमः इत्यतः अच् इत्यनुवर्तते। समासान्ताः तद्धिताः प्रातिपदिकात् प्रत्ययः परश्च इत्यादयः तत्र अनुवर्तन्ते एव। ततः सूत्रार्थः अस्ति द्रष्टव्यः। अस्तु, किं कथयति व्याख्याता? अनु अव तप्त एतेषां समाहारद्वन्द्वः उक्तमेव। एभ्यः परः यः रहस्शब्दः, रहस् इति सकारान्तः शब्दः भवति, नपुंसकलिङ्गे भवति, मनस् इति शब्दवत् रूपाणि भवन्ति। समीचीनं। रहस् शब्दः तस्मात् अच् स्यात्, खलु? रहस् इत्यस्मात् अच्, परन्तु कदा? यदि अयं रहस् अनु इत्यस्मात् परः भवति, अथवा अव इत्यस्मात् परः भवति, अथवा तप्त इत्यस्मात् वा परः भवति इति। तस्मात् अच् प्रत्ययः भवति। अग्रे किमुक्तं? रहः प्रकाशदेशः, अप्रकाशदेशः अन्धकारः, अथवा यत्र प्रकाशो न भवति इति, किल? तदुच्यते रहः, अथवा वस्तुतः अन्धकारार्थे न एकान्तार्थे उपयुज्यते। तत्र प्रकाशाभावः अपि एकान्तत्वेन वक्तुं शक्यते। प्रकाशः नाम कस्यचित् प्रकटनम् अथवा अप्रकटनं यत्र वर्तते तत् रहः इति, नाम एकान्तम् इति। अस्तु, उदाहरणे प्रविशामः। उदाहरणमस्ति अनुरहसम् इति। अनुपूर्वकात् रहस् इति शब्दात् समासान्तस्य अच् प्रत्ययस्य इदम् उदाहरणं वर्तते। एवं किल? तर्हि तत्र अनुरहसम् इत्यत्र कथं विग्रहः कर्तव्यः इति चेत् अनुगतं रहः इति कथयति। एवं खलु? कुगतिप्रादयः इत्यनेन समासः प्रातिपदिकसंज्ञा सुबुलुक् अनु रहस् इति अनुगतम् इत्यस्मिन् अर्थे अत्र अनु इति प्रादिः उपयुज्यते इत्यर्थः। समीचीनम्। अतः अनु रहस् इत्यस्मात् अन्ववतप्ताद् रहसः इत्यनेन सूत्रेण अच् इति प्रत्ययः। अतः अनु रहस् अनुरहस, रहस् शब्दः नपुंसकलिङ्गे इति कृत्वा परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन परवल्लिङ्गताम् आश्रित्य अनुरहसम् इति सिद्ध्यति। समीचीनम्। एवमेव अग्रे अवरहसम्
अवहीनं रहः इति विग्रहः इति कथयति। अग्रे कथयति उभयत्र प्रादिसमासः, नाम एतदुदाहरणद्वये प्रादिसमासः केन कोऽपि प्रादयः अत्र तत्र अवहीनार्थे अव इति प्रादिः पठितः, प्रादिः पठ्यते उदाहरणे। अत्यधिकम् एकान्तस्थलं यत् तद् अवरहसम् इत्युच्यते। अतः तत्र तदेव समासः प्रातिपदिकसंज्ञा सुब्लुक अवरहस् इत्यस्मात् अच् प्रत्ययः सूत्रेण केन अन्वव तप्ताद्रहसः इत्यनेन। तर्हि अवरहस् अवरहस पूर्ववत् सु अं पूर्वरूपम् अवरहसम् इति सिद्ध्यति। ततः तप्तरहसम् इत्यस्ति। तप्तं रहः इति विग्रहः इति। तप्तं रहः इत्यत्र तु कर्मधारयः केन विशेषणं विशेष्येण बहुलम् इत्यनेन। तप्तं रहः न अपरस्य कस्यचित् अप्राप्यं यत् स्थानम् इति केनचित् अर्थः उच्यमानः वर्तते व्याख्यात्रा अन्येन। तप्तं वस्तुतः इत्यस्य तु अर्थः अत्युष्णम् इति भवति खलु, परन्तु अत्र तादृशः अर्थः न स्वीक्रियते। नाम अन्येन केनचित् न प्राप्यते यत् एकान्तम्, अथवा दुष्करं यत् एकान्तं तस्य प्राप्तिः न एकान्तस्थलस्य प्राप्तौ तत्र दुष्करता इति प्रथमावृत्तिकारेण कश्चन अर्थः उक्तः वा इति एकवारं पश्यामि। पेदिः अनुगमायामे आम् किं तप्तरहसं तप्त एकान्तस्थान को प्राप्त इति। एकान्तस्थानं यद् वर्तते तत् तप्तं वर्तते, उष्णार्थः एव तत्र स्वीकृतः वर्तते। अस्तु, अग्रे प्रयोगः द्रष्टव्यः, यथा यत्र प्रयोगः व्यवहृतः वर्तते तत्र कः प्रसङ्गः, कस्मिन् प्रसङ्गे च अयं प्रयोगः व्यवहृतः इति द्रष्टव्यं, तत्र स्पष्टता भवति। अतः तप्तरहस् अच् तप्तरहस सु अं पूर्वरूपं तप्तरहसम् इति सिद्ध्यति। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं भवति किं? प्रतेरुरसः सप्तमी स्थात्। पदच्छेदः द्रष्टव्यः। प्रतेः पञ्चमी विभक्तेः एकवचनं भवति। उरसः इत्यपि पञ्चमी विभक्तेः एकवचनं भवति। सप्तमी स्थात् इति अपि पञ्चमी विभक्तेः एकवचनं भवति। सप्तम्यां तिष्ठति इति सप्तमी स्थः, तस्मात् सप्तमी स्थात् इति सप्तमी स्थात् इति एतस्य पदस्य विग्रहः। समीचीनम्। प्रकृते एतेन सूत्रेण अपि अच् प्रत्ययः एव विधीयते, अतः तस्य अनुवर्तनम् अत्र भवति। अच् प्रत्यन्वप पूर्वात् सामलोम्नः इत्यस्मात् ततः समासान्ताः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वम् अत्र आयाति। अर्थः द्रष्टव्यः। मूले तु अर्थः नोक्तः, यद्यपि स्पष्टः एव अस्ति अतः न उच्यते, तथापि अस्माभिः एकवारं चिन्तनीयः तावदेव। किं कथयति? सप्तम्यर्थे द्योतकतया वर्तते इति सप्तमीस्थम्, अथवा सप्तम्यर्थे द्योतकतया तिष्ठति इति सप्तमीस्थम् इति वा तत्र विग्रहः कर्तव्यः। पूर्वमपि अस्य पदस्य विग्रहः कृतः, व्याख्यात्रानुसारम् अस्माभिः दृश्यमानम् अस्ति अधुना। किं कथयति अग्रे? सप्तम्यर्थद्योतकात् प्रतेः परः यः उरुशब्दः, एवं खलु, तस्मात् अच् स्यात् इत्यर्थः। न वा? सप्तम्यर्थद्योतकः यः
इत्यस्मात् परः उरस् शब्दः सप्तम्यर्थद्योतकः कः अपेक्षितः प्रतिः इति अपेक्षितः एवं खलु सप्तम्यर्थद्योतकात् प्रतेः यः परः उरस् शब्दः वर्तते तस्मात् अच् प्रत्ययः भवति एवं खलु इति सूत्रार्थः न सप्तम्यर्थद्योतकः प्रतिः न अपेक्षितः सप्तम्यर्थद्योतकः उरस् इति अपेक्षितः एवं खलु नैव असङ्गतं सप्तम्यन्ते विद्यमानः यः प्रतिशब्दः तस्मात् परः यः उरस् शब्दः तस्मात् अच् प्रत्ययः भवति अस्तु उदाहरणं दृष्ट्वा स्पष्टो भविष्यति विषयः उरसि इति कथयति अग्रे व्याख्याता उरसि इति अनेन यदुच्यते तदेव प्रत्युरसम् इत्यनेन उच्येत इत्यर्थः इति उरसि इत्यस्य यः अर्थः वर्तते उरसि इत्यनेन यदुच्यते नाम उरसि इत्यनेन यः अर्थः ज्ञायते स एव अर्थः प्रत्युरसम् इत्यस्यापि भवेत् इत्यनेनापि उच्येत इत्यर्थः स्पष्टतया एव कथयति अग्रे इदानीं शङ्का परिहृता किं सप्तम्यर्थद्योतकः प्रति तावदेव प्रकृतिसप्तम्यर्थद्योतकः कः वर्तते प्रति इति वर्तते समीचीनं कथयति तस्य विभक्त्यर्थे विद्यमानस्य अग्रे अग्रे समास विधानमत्र वक्ष्यते विभक्त्यर्थे विद्यमानस्य अव्ययं विभक्ति इत्यादिना अव्ययीभावः इति भावः एवं खलु यथा अधिहरि इति तत्र विभक्त्यर्थे अधि इति उपयुज्यते स्म तद्वत् प्रकृते अपि प्रति इति उपयुज्यते सप्तम्यर्थे अतः अव्ययं विभक्ति समीपसमृद्धि इत्यादिना तत्र समासः भवति समीचीनं भवतु कथं विग्रहः तत्र उरसि इत्येव खलु विग्रहः कर्तव्यः अलौकिकविग्रहः तर्हि कथम् उरस् ङि प्रति यथा हरि ङि अधि इति कुर्मः स्मरेयुः भवन्तः इति भावयामि एवं खलु अव्ययं विभक्ति इति समासः प्रातिपदिकसंज्ञा सुब्लुक् ततः परम् अव्ययम् इति प्रथमानिर्दिष्टत्वात् प्रतीत्यस्य पूर्वनिपातः प्रति उरुस् यण् प्रत्युरुस् इति प्रत्युरुस् इत्यवस्थायां तत्र प्रतेरुरसः सप्तमी स्थात् इत्यनेन सूत्रेण अच् इति प्रत्ययः अतः प्रतेरुरुस् प्रत्युरुस् प्रत्युरसा उरुस् शब्दः तत्र नपुंसकलिङ्गे इति कृत्वा पर्वल्लिङ्गताम् आश्रित्य पर्वल्लिङ्गं द्वन्द्व तत्पुरुषयोः इत्यनेन नपुंसकलिङ्गमेव भवति अतः प्रत्युरसम् इति प्रयोगः सिद्ध्यति एवं किल तद् मूले किमुक्तं विभक्त्यर्थे अव्ययीभावः नाम अव्ययं विभक्ति इत्यनेन सूत्रेण प्रकृते विभक्त्यर्थे अव्ययीभावसमासः वर्तते इति तु अस्माभिः दृष्टमेव प्रत्युरसा इति लब्धे ततः परं तत्र अव्ययादाप्सुपः इत्यनेन सुब्लुक् प्राप्तः भवति परन्तु नाव्ययीभावादतों त्वपञ्चम्याः इति सूत्रम् अस्माभिः पठितमेव अस्ति तेन प्रकृते न भवति किन्न भवति सुब्लुक् न भवति अस्य अव्ययत्वे सत्यपि तन्न भवति इत्यर्थः समीचीनम् इति एतावान् विशेषः प्रतेरुरसः सप्तमी स्थात् इति सूत्रगतः वर्तते समीचीनं भवतु अग्रिमं सूत्रम् इदानीम् अस्माभिः पठनीयं वर्तते अग्रिमं सूत्रं भवति अनुगवमायामे इति पदच्छेदः क्रियते यदि तत्र अनुगवम् इति प्रथमाविभक्तेः एकवचनम् आयामे इति सप्तमीविभक्तेः एकवचनं भवति अच् समासान्ताः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वम् अनुवर्तते अतः तत्र सूत्रार्थः द्रष्टव्यः
मूले उक्तं किम् उक्तम्? एतन्निपात्यते दीर्घत्वे इति। नाम दीर्घत्वार्थे एतन्निपात्यते, नाम एतत् पदं निपात्यते। किं पदं निपात्यते? अनुगवम् इति। समीचीनम्। आगच्छन्तु व्याख्यानं प्रति। एतदिति अनुगवम् इति एतद् इत्यर्थः। समीचीनम्। अधुना अनुना अधुना इति न क्षन्तव्यः। अनुना दीर्घत्वे द्योत्ये अच् प्रत्ययान्तः निपात्यते इत्यर्थः। नाम दीर्घत्वार्थे द्योत्ये अच् प्रत्ययान्तः अयं शब्दः निपात्यते इति कथयति। आयामशब्दः दीर्घपरः इति भावः सूत्रे। आयामः तस्य दीर्घः इत्यर्थः भवति, अथवा दैर्घ्यम् इति वा अर्थः भवति। अतः तादृशदीर्घत्वार्थे अत्र अनुगवम् इति निपात्यते। कथयति अनुगवं यानम् उदाहरति। अनुगवं यानम्। समीचीनं। कथयति अनुगोशब्दात् अचि अवादेशः इति भावः। अनुगोशब्दः इति भवति। तस्मात् अत्र अच् इति समासान्तः भवति। समीचीनं। तस्मिन् समासान्ते सति प्रकृते किं भवति चेत् अनुगो अ, ततः अवादेशः अनुगव अ अनुगव इति सिद्ध्यति। अग्रे किं कथयति? यस्य चेति मूले उक्तं यस्य चायामः इति समासः। यस्य चायामः इति अव्ययीभावसमासः। अग्रे कथयति तथा च गोदैर्घ्यसदृशदैर्घ्यकं यानम् इत्यर्थः फलति इति भावः। यस्य चायामः इति सूत्रम् अस्माभिः अव्ययीभावप्रकरणे पठितं। यस्य दैर्घ्यम् अनुना द्योत्यते तेन लक्षणभूतेन अनुः समस्यते। अनुगङ्गं वाराणसी गङ्गाया अनु। गङ्गा दैर्घ्यसदृशदैर्घ्योपलक्षिता इत्यर्थः इति अस्माभिः विस्तरेण अव्ययीभावप्रकरणे पठितम् अस्ति। अतः यस्य चायामः इत्यनेन अव्ययीभावः भवति इति। एतेन साक्षात् अग्रिमः विषयः उक्तः। प्रक्रिया तु अस्माभिः विचारणीया। वयं जानीमश्च, तत्र नास्ति नूतनः विषयः। एवं खलु। गोः अनु इति तत्र लौकिकविग्रहः स्थाप्यते। गोङस् अनु इति अलौकिकविग्रहः भवति। अन्या प्रक्रिया तु अक्लिष्टा उक्ता च भवन्तः जानन्ति च। अस्तु इति एतावान् विशेषः एतत् सूत्रगतः भवतु। ततः अग्रे किं कथयति चेत् अग्रिमं सूत्रं पठनीयमस्ति अस्माभिः। एषः एतत् सूत्रगतः तु विचारः समाप्तः। सूत्रम् अस्ति द्विस्तावा त्रिस्तावा वेदिः इति। तत्र द्विस्तावा इति प्रथमाविभक्तेः एकवचनं भवति। त्रिस्तावा इत्यपि प्रथमाविभक्तेः एकवचनं भवति। वेदिः इति प्रथमाविभक्तेः एकवचनम् एव अस्ति। अच् प्रत्यन्वपूर्वासामलोमनः इत्यतः अच् अनुवर्तते। अन्ये अधिकाराः अनुवृत्तयश्च यथा पूर्वं ज्ञातव्याः समासान्ताः इत्यादयः। समीचीनं। किं कथयति? व्याख्याता यावती प्रकृतौ इति। अस्तु, ततः पूर्वं मूले किमपि अन्यद् उक्तम् अस्ति। सूत्रार्थः उक्तः अस्ति इत्यर्थः। किं कथयति मूले? अच् प्रत्ययः टिलोपः समासश्च निपात्यते। एतद्विषयत्रयम् अत्र निपात्यते। एकः तु अच् इति प्रत्ययः, अपरः टिलोपः टेः लोपः, अपि च समासविधानम्। तद् उदाहरणस्य तत्र रूपसिद्धिवेलायां स्पष्टं भविष्यति। क्व अच् आयाति क्व च
तत्र टिलोपः कस्यां स्थितौ टिलोपो भवति, समासः कुतः निपातनीयः इति कृत्वा निपात्यमानः वर्तते इति सर्वं पठिष्यते। भवतु। कथयति यावती प्रकृतौ इति मूले द्रष्टव्यम्। यावती प्रकृतौ वेदिः ततः द्विगुणा त्रिगुणा वा अश्वमेधादौ तत्र इदन्निपातनम्। अस्य सामान्येन अर्थं कथयामि। ततः परं तत्र विशिष्टार्थे अस्माकं प्रवेशः भविष्यति। समीचीनं। वेदे प्रकृतियागाः विकृतियागाः एवं यागाः प्रसिद्धाः भवन्ति। तत्र प्रकृतियागे यावद् वैशाल्यं यावत् तत्र तस्य लम्बत्वं च वेद्याः भवति प्रकृतियागे, ततः अपेक्षया द्विगुणाधिक्यम् अथवा त्रिगुणाधिक्यं तत्र अश्वमेधादिषु यागेषु यदि भवति तर्हि तत्र तादृश अर्थकथने प्रकृते इदन्निपातनं क्रियते। अतः एव उक्तवान् मूले यावती प्रकृतौ वेदिः, नाम प्रकृतियागे यावान् आकारः वेद्याः भवति प्रकृतियागे, ततः अपि अधिकः द्विगुणः आकारः वा त्रिगुणः वा आकारः अश्वमेधादि यागे भवेत् इति तत्र तादृशप्रसङ्गे सति इदं निपातनं क्रियते इत्यर्थः। इति तु तत्र सामान्यः अर्थः। सामान्यः किम्, अत्र विशिष्टोपि अर्थः अन्तर्भूतः। व्याख्यात्रा अत्र सप्रसङ्गं सप्रमाणं वक्ष्यते तावदेव। अन्यथा पङ्क्तेः अर्थः तु स्फुटः स्यात् अस्माकम् इति अहं भावयामि। तत्र इदं निपातनद्वयं क्रियते। किं द्विस्तावा त्रिस्तावा इति, द्विस्तावा इति त्रिस्तावा इति च। समीचीनम्। अस्तु, द्विस्तावा इति निपातनयुक्तस्यापि रूपसिद्धिः करिष्यते, त्रिस्तावा इत्यस्यापि वयं रूपसिद्धिं करिष्यामः। परन्तु प्रकृतपङ्क्तिविषये का पङ्क्तिः, या पङ्क्तिः अधुनैव अस्माभिः पठिता का, यावती प्रकृतौ वेदिः ततः द्विगुणा त्रिगुणा वा अश्वमेधादौ तत्रेदं निपातनं। तत्र प्रकृतियागविषये विकृतियागविषये अश्वमेधादिविषये वेदिप्रामाण्यादिविषये शास्त्रप्रामाण्यानि ततः सङ्कलय्य अयं व्याख्याता अस्माकं कृते अग्रे बोधयन् अस्ति। वयं तत्र सामान्येन समन्वयनं कृत्वा कुर्वन्तः अग्रे गच्छामः। समीचीनम्। अस्तु, किं कथयति यावती प्रकृतौ इति ततः अग्रे यतः अङ्गकलापस्य अतिदेशः सा प्रकृतिः वैदिकः विषयः एषः। समीचीनं। नाम प्रकृतिः का भवति इत्यर्थः। मीमांसादिषु एतत् सर्वं विस्तरेण चर्चितं भवति। अस्तु, अश्वमेधस्य प्रकृतिः अग्निष्टोमः। अग्निष्टोमयागः यः वर्तते सः यागः अश्वमेधस्य प्रकृतिः भवति। नाम प्रकृतियागः अग्निष्टोमश्चेत् तस्य विकृतियागः अश्वमेधयागः भवति इत्यर्थः। समीचीनम्। अश्वमेधस्य प्रकृतिः अग्निष्टोमः। कथयति अग्रे तत्र आम्नाताङ्गकलापानाम् अश्वमेधातिदेशात्। नाम आम्नाताङ्गकलापाः ये वर्तन्ते तेषाम् अश्वमेधे अतिदेशवशात् तत्र अग्निष्टोमस्य अग्निष्टोमस्य प्रकृतियागत्वम् अथवा प्रकृतित्वं लभ्यते इत्यर्थः। तत्र एतादृशप्रकृतिस्वीकारे तत्र कल्पसूत्राणाम् अग्रे प्रामाण्यं ददाति। किं कथयति तदुक्तं कल्पसूत्रेषु सर्वसोमक्रतूनाम् अग्निष्टोमः प्रकृतिः इति। नाम सोमक्रतूनां नाम सर्वेषां सोमयागानाम् अग्निष्टोमः प्रकृतिः भवति इत्यर्थः। सोमक्रतूनाम् अग्निष्टोमः प्रकृतिः इति अग्रे कथयति तस्मिन् अग्निष्टोमे वेदिपरिमाणं श्रुतम्।
अग्निष्टोमे वेदे वेदी कियती भवतु इति तत्र किञ्चन परिमाणं श्रुतं वर्तते। नाम वेद्याः आकारः, लम्बत्वं, वैशाल्यं कियत् स्यात् इति उक्तम् अस्ति। तद्विषये चर्चां करोति। यतोहि यदा अग्निष्टोमाख्ये प्रकृतियागे वेद्याः आकारः कियान्, ततः परमेव तस्य द्विगुणत्वं कियत्, त्रिगुणत्वं कियत् इति खलु निश्चयः ज्ञातः भविष्यति। अतः तस्य आकारस्य विषये अस्मान् परिचाययन् अस्ति ग्रन्थकारः, व्याख्याता ग्रन्थकारः इत्यर्थः। कथयति तत्र च 30 पदानि प्रक्रमा वा पश्चात् तिर्ष्ची, 36 प्राची, 24 पुरस्तात् तिरश्ची इति प्रकृतौ वेदिपरिमाणम् उक्तम् इति। एवं रीत्या तत्र वैदिके वाङ्मये प्रकृतियागे वेद्याः प्रमाणम् एतावत् स्यात् इत्यर्थः। समीचीनम्। अस्यां तु वेद्याम्, अस्यां कस्याम्, अश्वमेधयागस्य या वेदी वर्तते, या च यश्च यागः तत्र विकृतियागः वर्तते। अस्यां तु वेद्यां ततः द्विगुणितं, नाम यावान् आकारः अस्मिन् उपरि अस्यां पङ्क्तौ उक्तः, 30 पदानि प्रक्रमा वा पश्चात् तिरश्चि इत्यादिषु यावान् आकारः उक्तः, तस्य आकारस्य अपेक्षया तत्र तदेव किं कथितम्, अस्यां तु वेद्यां ततः द्विगुणितं त्रिगुणितं च क्षेत्रपरिमाणम् उक्तम्। कल्पसूत्रेषु ततः उक्तम्। अग्रे कथयति तत्रापि प्रामाण्यं ददाति। 28 पदसहस्रं महावेदिः इति। अग्रे कथयति पदग्रहणम् अत्र, नाम पदसहस्रम् इत्यत्र यत् प्रामाण्यं दत्तं कल्पसूत्राणां, पदग्रहणम् अत्र प्रक्रमस्य अपि उपलक्षणं। नाम प्रक्रमं नाम सर्वतः इत्यर्थः, विवक्षितः स्यात्। वैदिकाः अस्मिन् विषये तत्र जानीयुः, ते प्रष्टव्याः। तथा च कथयति अग्रे, तथा च प्रकृतौ अग्निष्टोमे, नाम प्रकृतियागः यः वर्तते अग्निष्टोमः इति, तत्र प्रकृतौ अग्निष्टोमे यावती वेदिः तदपेक्षया द्विगुणा त्रिगुणा वा अश्वमेधादौ वेदिः अस्ति। समीचीनं। तत्र आश्वमेधिकवेद्यां, नाम आश्वमेधिकवेदी या वर्तते, नाम अश्वमेधयागं निमित्तीकृत्य या वेदी निर्मीयमाणा वर्तते, आश्वमेधिकवेद्याम् अभिधेयायां द्विस्ता वा त्रिस्ता वा इति च भवति इत्यर्थः। समीचीनम्। अग्रे कथयति संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसु च। इदानीं द्विस्ता वा त्रिस्ता वा इति निपातितयोः शब्दयोः तत्र व्युत्पत्तिप्रकारं कथयति। नाम किं किं निपातितं, किं किम् अत्र कः कः प्रत्ययः, का सम्भावनाः सूत्रैः सम्भवन्ति, क्व कस्य कस्य निपातनम् इति सर्वम् अग्रे चर्चयिष्यते। संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसु च तद्धितेषु इदं सूत्रं पठिष्यते। तत्र द्वित्रिचतुर्भ्यः सुच, कृत्वसुचः अपवादः सुच इति अस्ति। इति द्विशब्दात् क्रियाभ्यावृत्तौ सुचि कृते द्विरिति त्रिरिति च रूपं। द्विशब्दात् सुच क्रियते, सुचः स इति अवशिष्यते, सस्य रुत्वे विसर्गे द्विः इति। त्रि इत्यस्मादपि सुच क्रियते, स इति अवशिष्यते, त्रिस् सस्य रुत्वे विसर्गे त्रिः इति। सुप्रत्ययः यः आयाति तस्य तु हल्ङ्यादिनलोपः भवति, अपि च द्विः त्रिः इत्यनयोः अव्ययत्वं भवति। कृत्वसुजन्तानामपि अव्ययत्वं वर्तते, अव्ययत्वं भवति, सुजन्तानामपि अव्ययत्वं भवति। तद्धितप्रकरणे विस्तरेण पठिष्यते। आम्, संख्यायाः क्रियाभ्यावृत्तिगणने इति सूत्रं तु अस्माभिः असकृत् तत्र प्रकरणेषु चर्चितं वर्तते। समीचीनं। ततः तत् प्राकृतं परिमाणम् अस्याः, नाम द्विः त्रिः इति, नाम द्विगुणितं त्रिगुणितं च यत्
तादृशं प्राकृतं परिमाणम् अस्याः, प्राकृतं नाम प्रकृति यागस्य यत् परिमाणं तदपेक्षया तत्र द्विगुणं त्रिगुणम् इति अस्याः वेद्याः अस्ति इति तावती। एवं खलु? तच्छब्दात् तत्र परिमाणे परिमाणार्थे वतुप्रत्यये सति तावती इति प्रयोगः सिद्ध्यति। स्त्रियां तत्र ङीं प्रत्ययः भवति, तावती इति सिद्ध्यति। अग्रे कथयति प्राकृतपरिमाणेति यावत् इति, नाम प्राकृतपरिमाणं तत्र एतावत् भवति इति कथयति। द्विरिति तच्छब्दार्थे प्रकृतिपरिमाणे अन्वेति इति, नाम तच्छब्दार्थः यः वर्तते, यः च प्रकृतिपरिमाणार्थे तत्र प्रयुक्तः वर्तते तावती इत्यत्र, तत्र द्विः इत्यस्य अन्वयः भवति इत्यर्थः। प्रकृतिपरिमाणार्थे गम्यमाने द्विः इत्यस्य तत्र सम्बन्धः, अन्वयः इत्यर्थः। कथयति द्विः तावती इति विग्रहः, द्विस्तावा इत्यस्य अयं विग्रहः कर्तव्यः। कः? द्विः तावती इति लौकिकविग्रहः। अग्रे कथयति द्विरावृत्तं नाम द्विः आवृत्तं प्राकृतं यत्परिमाणं तद्वति आश्वमेधिकी वेदी इत्यर्थः। कस्य अर्थः? द्विस्तावा इत्यस्य अर्थः, अथवा द्विः तावती इत्यस्य अर्थः। समासः तु अग्रे कर्तव्यः, समासान्तप्रत्ययोऽपि कर्तव्यः अस्ति। द्विः आवृत्तं प्राकृतं यत् परिमाणं, नाम प्राकृतं यावत् परिमाणं वर्तते अग्निष्टोमस्य, तस्य द्विः आवृत्तम् अत्र, नाम इतोपि तद् द्विगुणित्वं भजते इति। यत् परिमाणं तद्वती नाम तेन युक्ता आश्वमेधिकी वेदिः भवति इत्यर्थः। वेदिशब्दः पुंलिङ्गे ईकारान्तः अपि दृश्यते, कृतिकारादत्तिनः इति द्रष्टव्यं तत्र। अस्तु, वेदी इति दीर्घ ईकारान्तत्वमपि दीर्घ ईकारान्तः प्रयोगः अपि दृश्यते। वेदिः इति ह्रस्व ईकारान्तोऽपि अस्ति। विशेषस्तु कृतिकारादत्तिनः इत्यत्र गत्वा पश्यन्तु, सम्भवति चेत् दीर्घ ईकारान्तमपि स्वीकुर्वन्तु। अस्तु, कथयति अत एव निपातनात् द्विस्तावती इति प्रयोगस्तु नापेक्षितः, द्विस्तावा इति प्रयोगः खलु अपेक्षितः। अतः कथयति अत एव निपातनात् समासः, प्रकृते समासः न सम्भवति। समासयोग्यताः समासाय विहितेभ्यः सूत्रेभ्यः अत्र न लभ्यमाना वर्तते। अतः निपातनादेव समासः वक्तव्यः। ततः अच् प्रत्ययः, का स्थितिः आयाता? द्विस् तावती अच्, द्विस्तावती अ। अग्रे कथयति अच् प्रत्ययः अपि एतेनैव सूत्रेण निपात्यते। अग्रे कथयति तावती शब्दस्य भस्याढे तद्धिते इति पुंवत्वे ङीपो निवृत्तौ, नाम भस्याढे इत्यनेन तत्र भस्याढे तद्धिते इत्यनेन पुंवद्भावः क्रियते। तर्हि तावती इत्यस्य स्थाने तावत् इति अवशिष्यते खलु। किं कथयति पुंवत्वनिवृत्तौ, पुंवत्वे किं कथयति भावति इति पुंवत्वे ङीपः निवृत्तौ, पुंवत्वे सति निवर्तते, तस्य निवृत्तिः भवति। एवं खलु। तर्हि का स्थितिः आयाता? पुंवत्वे सति द्विस् तावत् अ, समीचीनं। कथयति अग्रे प्रत्ययस्य अडित्वेपि, अच् इति यः प्रत्ययः सः तु डित् नास्ति, अडित्वेपि प्रकृतेर्नान्तत्वाभावेपि, प्रकृतिश्च अत्र या वर्तते का द्विस्तावत् इति, तावत् इति या प्रकृतिः वर्तते तस्याः नान्तत्वाभावेपि तस्याः नकारान्तत्वं नास्ति, तथापि टिलोपः निपात्यते एतेन सूत्रेण। तावत् इत्यत्र विद्यमानः यः टिभागः अत् इति, तस्य लोपः भवति। किम् अवशिष्यते? द्विस्ताव् अ, द्विस्ताव, ततः अदन्तत्वाट्टाप् द्विस्तावा इति प्रयोगः भवति। साक्षात् एवमेव त्रिस्तावा इति प्रयोगः अवगन्तव्यः। त्रिः तावती इति तत्र विग्रहः स्थापनीयः। त्रिस् तावती सु, एवम् अलौकिकविग्रहः। एवमेव गत उदाहरणे अपि
ततः अग्रिमा प्रक्रिया सर्वापि द्विस्तावा इति पदवत्। अतः त्रिस्तावा इत्यत्रापि निपातनवशात् निपातनेन तत्र अच प्रत्ययः टिलोपः समासश्च प्रकृते अपि निपातनीयः इत्यर्थः। समीचीनम्। एवञ्च एतावान् विशेषः अस्मिन् सूत्रे भवति। भवतु। अग्रिमं सूत्रं तर्हि वयं नैव अग्रिमसूत्रात् पूर्वं प्रत्युदाहरणविचारः अत्र अवशिष्टः अस्ति, तद् आदौ पश्यामः। किं द्विस्तावती त्रिस्तावती रज्जुरिति मूले उक्तं, किं वेदिरिति किं द्विस्तावती त्रिस्तावती रज्जुः इति। वेदिशब्दः ईकारान्तः कोशेषु अस्ति वा इति एकवारम्। अत्र सर्वत्र इकारान्तः ह्रस्व इकारान्तः एव प्रयुक्तः। एकक्षणं। वेदी अस्ति वेदी कृतिकारादक्तिनः तदेव यः मया उक्तः नियमः। अतः उभयथापि भवति। नदीवत् दीर्घ ईकारान्तत्वमपि अस्ति, मतिवत् ह्रस्व ईकारान्तत्वमपि अस्ति। अतः तत्र अवश्यम् अवधानं कुर्वन्तु। अस्तु। तर्हि वेदिरिति किं मूले वेदिरिति किं द्विस्तावती त्रिस्तावती रज्जुः। अत्र वेद्याः अर्थः नास्ति खलु, तदेव कथयति व्याख्याता। अत्र वेद्याम् अप्रवृत्तेः वेद्याः प्रवृत्तिः नास्ति। अत्र अच् प्रत्यये टिलोपसमासाः न भवन्ति इत्यर्थः। कुतः? रज्जोः द्विगुणत्वविषये अत्र चर्चा क्रियमाणा वर्तते। रज्जोः वा रज्ज्वाः वा, रज्ज्वाः इति वक्तव्यं। धेनुशब्दवत् खलु रूपं, स्त्रीलिङ्गे शब्दः अयं। रज्ज्वाः तत्र वेदित्वं न वेदित्वप्रसङ्गः नास्ति। द्विगुणत्वम् अथवा त्रिगुणत्वम् अत्र नोच्यमानम् अस्ति। अत्र रज्ज्वाः द्विगुणत्वं त्रिगुणत्वं वा उच्यमानं वर्तते। अतः अत्र अच् प्रत्यये टिलोपसमासाः इति न भवन्ति, यथा अस्माभिः वेद्यर्थे पठिताः द्विस्तावा त्रिस्तावा इत्यत्र। तथा च प्रत्युदाहरणे द्विः इति भिन्नं पदं, समासोऽपि नास्ति अत्र। द्विः इति पृथक्, तावतीति पृथक्, त्रिः इति पृथक्, तावतीति पृथक्। त्रिः रज्जुः अर्थात् त्रिगुणिता रज्जुः इत्यर्थः। द्विः रज्जुः द्विगुणिता रज्जुः इत्यर्थः। द्विस्तावा त्रिस्तावा इत्यत्र तु निपातनेन समासः कृतः, समासप्रवृत्तेः अप्राप्तौ। प्रकृते तु समासोऽपि न भवति। अतः पृथक् एतत् पदद्वयं वर्तते, द्विस्तावती द्विः तावती त्रिः तावती इत्यर्थः। समीचीनम्। इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। समीचीनं भवतु। ततः अग्रिमं सूत्रं वर्तते, तद्वयं पठामः। सूत्रं भवति उपसर्गादध्वनः इति। उपसर्गात् इति पञ्चमीविभक्तेः एकवचनम्, अध्वनः इत्यपि पञ्चमीविभक्तेः एकवचनम्, अच् समासान्ताः तद्धिताः इत्यादि सर्वम् अनुवर्तते। तत्र अध्वन् शब्दः पुल्लिङ्गे भवति इति वयं जानीमः। अध्वा अध्वानौ अध्वानः एवं रीत्या रूपाणि भवन्ति, शर्मन् शब्दवत्। सूत्रार्थः द्रष्टव्यः। मूले तु सूत्रार्थः न उक्तः, साक्षात् उदाहरणमेव उक्तं। सूत्रार्थचर्चा व्याख्यात्रा क्रियते। किमुच्यते? उपसर्गात् परः यः अध्वन् इति शब्दः, अध्वन् शब्दः, तस्मात् अच् स्यात् इत्यर्थः। समीचीनम्। उदाहरणं दत्तं मूले, किं प्राध्वोरथः इति कथयति। प्राध्वोरथः तर्हि लौकिकविग्रहः। नैव प्राध्वः इति प्रयोगः खलु साधनीयः वर्तते। प्राध्वः इति तु रथस्य विशेषणं वर्तते। अतः प्रकृते अलौकिकविग्रहस्तु तत्र कथयति अग्रे, अत्यादयः इति समासान्तात् अच्, नाम अत्यादयः क्रान्ताद्यर्थे द्वितीयया इत्यनेन अत्र समासः कर्तव्यः। तथा चेत् कथं विग्रहः कर्तव्यः अत्र लौकिकविग्रहः इत्येतत् प्रगतः अध्वानम् एवं विग्रहः कर्तव्यः। प्रगतः अध्वानम् इति लौकिकविग्रहे सति
अलौकिकविग्रहः तत्र भविष्यति। प्र अध्वन् अम्, प्रगतः इत्यस्मिन् अर्थे अत्र प्र इति उपयुज्यते। अत्यादिषु प्र अपि अन्तर्भवितुम् अर्हति विशिष्टार्थे। अतः कुतः अन्तर्भवितुम् अर्हति? सजातीयत्वात्। यद्यपि प्र कदाचित् अति इत्यस्मात् पूर्वं पठितः स्यात् क्व प्रादिषु, तस्य अत्र ग्रहणं भवितुम् अर्हति। अस्तु, अतः अत्यादयः इति समासान्तात् इत्यनेन प्रकृते समासः। ततः अच् किं लभ्यते? प्र अध्वन् सवर्णदीर्घः प्राध्वन् अ, ततः कथयति अग्रे नस्तद्धिते इति लोपः। तेन टेः लोपः भवति। किमायाति? प्राध्व प्राध्व। रथ इत्यस्य विशेषणमिदमिति कृत्वा सुप्रत्ययः सस्य ऋत्वे विसर्गे प्राध्वः रथः इति प्रयोगः भवति सिद्धः इति च एतावान् विशेषः अस्मिन् सूत्रे। समीचीनम्। अग्रे समासान्तस्य अस्माभिः निषेधप्रकरणं पठ्यते। नञस्तत्पुरुषात् किमः क्षेपे, नञस्तत्पुरुषात् न पूजनात् किमः क्षेपे, नञस्तत्पुरुषात् तथो विभाषा इत्यादि। तेन च सर्वसमासान्तप्रकरणस्यास्य उपसंहारः कदाचित् अग्रिमे पाठे स्यादिति भावयामि। भवतु नाम इति एतावान् विशेषः एतावत्पर्यन्तं समासान्ते पठितः भवतु। इतः अग्रे अग्रिमपाठे पठिष्यामः। अत्रैव उपसंहरामः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।